इति कविताम् आलपामि। देवात्मनो हिमवद खलु सन्निधानात् सर्वोन्नतेति जगति प्रतिदा धरित्री लोकोत्तरस्य पुरुषस्य हि गान्धिनाम्नो जन्मग्रहा जगति तुङ्कतर बभूव त्यक्तेन पुङ्क्तुम् इति तत्त्वमुदीरयन्त उच्चैर्वदन्त्युपनिषत् वचनानि यत्र तस्मात् हृदे भवति कुत्र महात्मनोऽस्य त्यागोज्ज्वलस्य महस प्रकटप्रभाव सम्मोहनं मोहनदासवृत्तं योपाहरत् मानुषमानसानि त्यागेन हासेन च सेवनेन चरित्रशुद्ध्या तपसा च भक्त्या दरिद्रनारायणसेवयैव देवार्चना चेत्यवदार्य सम्यक् दीनान् दरिद्रान् व्यतितान् अनाथान् उद्धर्तुमश्चन् निजसेवया ये भारते ह्यति पुरातनकाततोऽपि सम्पीडिता यतितरं व्यतिता अवाल्सुः अस्पृश्यतान्तनरगे विनिपादिनाश्च तेषां सुसेवनमपुत् गलु गान्धिमार्ग ये मर्दिदा हरिजन इति चिन्तयन् वै तानुत्थतार करुणार्द्रमना महात्मा तेषां कुटीषु च वसन् परमं हि सत्यमन्वेषयन्नतितरां मुदितो बभूव हिंसाविहीनश्च निरायुधश्च संयुक्तसाम्राज्यमनस्तसूर्यं स्वराष्ट्रयानं हि निनाय लक्ष्यं गीता गुरो प्रेरणया महात्मा जात्याभिमान मदमत्सरवर्गभेद विद्वेषलोपमदिरोत्सवदुर्गुणानाम् उच्चाटनार्थमिह भारतराष्ट्रदेहात् तद्गान्धि तत्त्वमधुना परिपालयामाम् तद्गान्धि तत्त्वमधुना परिपालयामाम् ಧನ್ಯವಾದ.